नमो नमः। ई पाठशालायां भवतां समेषां छात्राणां हार्दिकं स्वागतम्। इदानीं ज्योतिषगणित विषये एकादशपत्रे सिद्धान्तत्वविवेकस्य एकादशपत्रे षष्ठः पाठः निर्धारितो वर्तते। षष्ठे पाठेऽस्मिन् मध्यं ग्रहानयनम् अयं पाठः वर्तते। अयवो छात्राः आदौ जिज्ञासा जायते किन्नाम मध्यं ग्रहानयनम्। गणितात् आगताः ग्रह मध्यं ग्रह कथ्यते। कस्यचित् पाठस्य कानिचन उद्देश्यानि भवन्ति, तानि उद्देश्यानि भवतां समक्षम् उपस्थाप्यते। अस्य पाठस्य अध्ययनेन भवान् मध्यं ग्रहानयनं कर्तुं दक्षो भविष्यति। मध्यं ग्रहस्य प्रयोजनं प्रतिपादयितुं निपुणः भविष्यति। कमलाकरभट्टस्य मते मध्यं ग्रहानयनं वर्णयितुं चतुरः भविष्यति। ततः परं भास्करमते मध्यं ग्रहानयनं कर्तुं सक्षमः भविष्यति। ब्रह्मगुप्तमते मध्यं ग्रहसाधनं कर्तुं कुशलः भविष्यति। सूर्यसिद्धान्तमतानुसारं मध्यं ग्रहानयनं प्रतिपादयितुं सक्षमः भविष्यति। गणेशदैवज्ञमतेऽपि मध्यं ग्रहानयनं कर्तुं चतुरः भविष्यति। इदानीं भवतां समक्षम् अस्य पाठस्य परिचयः प्रस्तूयते। अयवो छात्राः आदौ तत्र जिज्ञासा जायते को नाम मध्यं ग्रहः, मध्यं मानेन आगतः ग्रहः मध्यं ग्रहः। ग्रहाः स्वस्वप्रतिवृत्ते भ्रमन्ति, तत्र गणितेन आनीतफलं कक्षावृत्तियं भवति। एवम् अत्र कक्षावृत्तस्तमध्यं ग्रहः दृश्यो न भवति, यतो हि मध्यं ग्रहाणां साधनम् अनुपातेनैव उपलभ्यते। तत्र तैरासिकगणितमाध्यमेन यदि कल्पपुदिनैः कल्पग्रहभगणाः लभ्यन्ते, तदा अहरगणैः किम् इति साध्यते। ग्रहाः स्वकक्षाख्यवृत्ते नीचोच्चेन वा आकृष्टाः सन्तः विलक्षणगतेः प्राप्नुवन्ति। अतः तेषां स्थानानि अपि पृथक् प्रतीक्षणं भवन्ति। एवम् अत्र मध्यं पदस्य उदाहरणपूर्वकं ज्ञानं क्रियते। एकस्मात् स्थानात् एकः तत्र लघुकन्दुकः प्रक्षिप्तः, सा त्रिमिनिटाख्यकाले शतत्रयहस्तपरिमितं दूरे गतः। अत्रानुपाता क्रियते यत् सा कन्दुकः प्रतिमिनिटाख्यकाले कियद्दूरे गतम् इति। तदा त्रीण भक्तः प्रतिमिनिटाख्ये शतं हस्तमितं दूरं गतम्। इदं कन्दुकस्य मध्यमं मानं भवति, परन्तु कन्दुकस्य स्पष्टा गति प्रतिक्षणे विलक्षणा आसीत् इति गतिविषये नियमो साध्यते। तत्र गतिनियमवशात् सा कन्दुकः प्रथम एकमिनिटाख्ये 1.50 हस्ते दूरं गतः आसीत्। एवम् अपरे द्वितीये मिनिटाख्ये एकं द्वितीये 0 हस्तम्, एवञ्च अपरे तृतीये मिनिटाख्यकाले च 3.0 हस्तं यावत् गतम्। संयोजनेन सति कन्दुके 3 मिनिटाख्यकाले तत्र 1.50 धनं 1.20 तदा 3.0 एवं सर्वम् आहत्य 3.00 हस्तपरिमितं गतः। यः प्रत्यक्षदृष्टे सति उपलभ्यते। अतोऽत्र प्रथम एकमिनिटाख्ये मध्यमादूरे शतं, तत्र स्पष्टमानं 85.00 हस्तपरिमितम् इति भवति। अनेन प्रकारेण तत्र 1.50 ऋणं 1.00 तदा 50, अनयोः अन्तरं 50, मध्ये यदन्तरं तदेव फलितम् इति आचार्यैः कल्पयामास। आधुनिकैः अयं विधिः त्वरितगति मोशन् अण्डर् एक्सलरेशन् नाम्ना गृह्यते। एवम् अत्र मध्यमाग्रहः कक्षाप्रमाणकालप्रमाणाभ्यां सिद्ध्यति। एवमेव ग्रहाः कन्दुका एव मध्यममानात् स्पष्टमानं धारयन्ति। प्रायः सर्वेषु सिद्धान्तग्रन्थेषु अपि पूर्वं मध्यमो नाम अधिकारा एव उपलभ्यते। तथा हि मध्यममानेन एव स्पष्टमानज्ञानं कर्तुं शक्यते। यथोक्तं मरीचिटीकाकारैः यत् हलादेशार्थं
स्पष्टग्रहाणाम् आवश्यकत्वेन निरासरेण तस् साधनस्य आवश्यकत्वात् तदाश्रयहेतुभूतमध्यम् गणितप्रतिपादिकम् मध्यमाधिकारम् प्राङ् निरूप्यते। एवम् अत्र अहर्गणानीतो ग्रह मध्यमः आकाशे विलोक्यमाणे सति न सन्दृश्यते। यथोक्तम् मल्लारीमहाभागेन सूर्यसिद्धान्ते यत् अहर्गणात् साधितो यो ग्रह सा मध्यमः, यतो हि यन्त्रवेधेन आकाशे विलोक्यमाने तावन् ग्रहो न दृष्टः, किञ्चित् अन्तरम् दृष्टम् गते विसदृश्यत्वात् ग्रहणागवे इति प्रतिपादितम्। अयो छात्राः, कानिचन पारिभाषिकपदानि भवतां समक्षं तत्र उपस्थाप्यन्ते। आदौ कल्पः, कल्पः नाम एकस्मिन् कल्पे एकसहस्रमहायुगानि भवन्ति। एकः कल्पः ब्रह्मणः दिनम् उच्यते, तावन्मिता ब्रह्मणः रात्रिः च भवति। एकः कल्पः तदा शून्य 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 महायुगानि, अर्थात् एकस्मिन् कल्पे एकसहस्रमहायुगानि भवन्ति। एकः कल्पः ब्रह्मणः दिनम्, अपरः कल्पः ब्रह्मणः रात्रिः उच्यते, अतः कल्पद्वयात्मकः कालः ब्रह्मणः अहोरात्रम् कथ्यते। इतः परम् सावन्दिनम्, सावन्दिनम् नाम सूर्योदयद्वयान्तर्वर्तिकालः सावन्दिनम् उच्यते। सूर्यसिद्धान्तेऽपि उक्तम् उदयादुदयम् भानोः भूमिसावनवासरः इति सावन्दिनविषये सूर्यसिद्धान्ते उक्तम्। सिद्धान्तशिरोमणोऽपि भास्कराचार्येण उक्तम् इनोदयद्वयान्तरम् तदर्घसावनम् दिनम् तदेव मेदिनी दिनम्। अनेन एकस्मात् सूर्योदयात् द्वितीयो सूर्योदयम् यावत् सावन्दिनम् भवति, तदनन्तरम् च भगणः। भगणानाम् पूर्ववत्या रवि यावता कालेन भचक्रम् द्वादशराशीन् भुक्ते तावान् एकः भगणः कथ्यते, अर्थात् द्वादशराशिनाम भोगकालः भगणः कथ्यते। इतः परम् मध्यम् खगः, मध्यम् खगानाम् मध्यममानेन आगतो ग्रह मध्यम् खगः मध्यम् ग्रहः कथ्यते। अहर्गणः, अहर्गणानाम् अहिनाम् दिनानाम् गणः समूहः अहर्गणः कथ्यते। कलः नाम वृत्तात्मके चक्रे त्रि षड् शून्य अंशाः भवन्ति, अर्थात् षष्टधिक त्रिशत अंशाः भवन्ति, तस्य एकः भागः एकांशः भवति, तस्य एकांशस्य षष्ट्यंशः भागः एका कला भवति। वृत्तचक्रम् त्रि षड् शून्य अंशाः, तदा एकः अंशः बराबर षष्टिकलाः, एककलाः बराबर षष्टिविकलाः, तदा वृत्तचित्रम् भवतां समक्षम् तत्र प्रस्तूयते। कल्पबुधनैः कल्पग्रहभगणाः लभ्यन्ते, तदा अहर्गणेन किम् भगणादिको मध्यम् ग्रहः। यदि कल्पबुधनैः कल्पग्रहभगणाः लभ्यन्ते, तदा अहर्गणैः किम् भगणादि मध्यम् ग्रहः अनुपातेन तत्र शाद्यते। श्लोकः, सृष्टि कल्पभगणैः दिनसङ्गा सङ्गुणः कथित कुदिनैश्च भाजिता फलसमा भगणाद्याः मध्यमा रविमुखाः प्रभवन्ति। लङ्कार्धरात्रे किल मध्यार्घचिह्ने चैके द्विगुणोद्भवास्ते साध्यस्तु ताः तदगतयः कलाद्या स्युः मध्यमा मध्यखगप्रसिद्ध्यैः। अस्य श्लोकस्य अयम् आशया आचार्यः प्रतिपादयति सृष्टिकल्पभगणैः, अर्थात् सृष्ट्यादिता कल्पभगणैः दिनसङ्गः अर्थात् अहरगणः, सङ्गुणः अर्थात् सङ्गुणितः, कथित कुदिनैश्च भाजितः, कथित कल्पसावन्दिनैश्च भक्तः, हलसमाः भगणाद्याः रविमुखाः मध्यमाः, हलसमाः भगणाद्याः रविमुखाः मध्यमाः इत्यर्थः। अर्थात् फलसमाः भगणादयाः सूर्यादिग्रहाः मध्यम् ग्रहाः प्रभवन्ति भवन्ति इत्यर्थः। अथ लङ्कार्धरात्रेः मध्यार्क चिह्न किल चैक द्युगणोद्भवाः ते साध्याः, अर्थात् लङ्कायाम् अर्धरात्रिकाले मध्यार्कचिह्ने निश्चयेन एकाः अर्गणोत्पन्नाः ते मध्यमाः ग्रहाः प्रसाध्याः साधिताः मद्दखप्रसिद्ध्यैः, अर्थात् तेषाम् मध्यम् ग्रहाणयनम् गतयः कलाद्याः मध्यम् गतयाः भवेयुः। मध्यम् ग्रहप्रसिद्ध्यैः मध्यम् ग्रहाणयने प्रसिद्धाः सन्ति।
अस्य श्लोकस्य अयम् आशयः आचार्यः प्रतिपादयति कल्पसावन्दनैः कल्पसावन्दनैः सृष्टिकल्पभगणाः लभ्यन्ते तदा अहर्गणेन किम् इति तदा भगणादिक मध्यमं मगणादिको मध्यं ग्रहः स्यात् अर्थात् सृष्टिकल्पभगणैः अहर्गणः सङ्गुणितः कथित कल्पसावन्दनैश्च भक्ता तदा प्राप्तफलभगणादयाः मध्यं ग्रहाः लङ्कायाम् अर्धरात्रिकालिकाः प्रभवन्ति मध्यं ग्रहाणां मध्यं कतियोपि मध्यं ग्रहानयने प्रसिद्धाः सन्ति तदा उच्यते नन्देशवोष्टौ तरणे खचन्द्रशैलाः सराग्ने प्रमिताः वेदोश्च तदुच्य मुक्ति सडिडाब्धया तत पातश्च रामाश्च शिवा विलोमा रूपाग्नया षड् द्विमिताः कुजस्य तथेषु सिद्धाश्च रदातु यतुङ्गे गुरोशराः खं भृगुतुङ्गकस्य षडङ्गकाः नाङ्मिताः सनेर्द्वे अर्थात् अस्य श्लोकस्य अयम् आशया आचार्यः प्रतिपादयति तरणेः अर्थात् सूर्यस्य नन्दाः नव इषवः पाञ्च अष्टौ अष्ट अङ्कानां वामतो गतिः अनेन प्रकारेण पञ्च नव कला अष्टविकलाः मानं भवति विधोश्च अर्थात् चन्द्रस्य खचन्द्रशैलाः सराग्निप्रमिताः विदोः चन्द्रस्य खं शून्यं चन्द्रः एकः शैलाः सप्त सराः पञ्च अग्नयः त्रयः अर्थात् अङ्कानां वामतो गति अनेन प्रकारेण तत्र सप्त एक एक शून्य त्रि पञ्च तत्र मानं भवति विदोश्चौश्च मुक्तिः षड् षड् इलाब्धयः अर्थात् विदोः चन्द्रस्य उच्चमुक्ति उच्चगति षड् अर्थात् षड् इला अर्थात् एकः अवधया अर्थात् चत्वारि एवम् आहत्य सर्वम् आहत्य षड् षड् कलाः चत्वारि एक विकलाः तत्पादस्य रामस्य शिवः विलोमात् चन्द्रपादस्य रामाः अर्थात् त्रयः शिवाः अर्थात् एकादश रामः अर्थात् बलरामः रामः परशुरामः इत्यर्थः अर्थात् त्रिसङ्ख्यः तत्र गृह्यते शिवाः एकादशः विलोम गते अर्थात् त्रिकला एकादशविकला असमानं भवति कुजस्य रूपाग्नया षड्द्विमिताः अर्थात् कुजस्य भौमस्य रूपाग्नया रूपम् एकम् अग्नयः त्रीणि आहत् त्रि एक तत्र मानं भवति षड्द्विमिताः षड् अर्थात् षड् द्विमिता अर्थात् द्वि आहत् द्वि षड् षड्विंशति अर्थात् त्रि अर्थात् त्रि एकं कलः द्वि षड् तत्र विक्लात्मकः विक्लात्मकं मानं भवति ज्ञातुङ्गे तथेषु सिद्धाः च रदाः ज्ञातुङ्गे बुधे तथा इषु अर्थात् पञ्च सिद्धः अर्थात् चतुर्विंशति रदः अर्थात् द्वा द्वा त्रिंशत् सर्वम् आहत् द्वि चत्वारि पञ्चकला त्रीणि द्वि विकलाः तत्र मानं प्राप्यते गुरोः सराः खम् अर्थात् गुरोः अर्थात् बृहस्पतेः सराः अर्थात् पञ्च खम् अर्थात् शून्यं सर्वम् आहत् पञ्चकला शून्यविकला भृगुतुङ्गस्य षडङ्गकाः नाङ्गमिताः भृगुतुङ्गस्य शुक्रोच्चस्य षड् अङ्ककाः षड् अर्थात् षड् अङ्कका अर्थात् नव आहत् अङ्कानां वामतो गति अनेन प्रकारेण नव षड् नाङ्गमिता अर्थात् अष्ट शनेः द्वे तत्र विकलात्मकं मानं भवति अस्ति श्लोकस्य अयम् आशयः आचार्यः तत्र प्रतिपादयति सूर्यसिद्धान्तेऽपि उक्तम् सृष्ट्यादितः मध्यं गत्या अध्याब्धिग्रहैः कियन्ता सा अव्यभगणाः परिपूर्तिताः जाताः एतस्य ज्ञानार्थं सर्वप्रथमम् अहरगणः साधनीयः अर्थात् सर्वेषु सिद्धान्तग्रन्थेषु आचार्यैः अहरगणः साधनं कृतम् तदुपरान्तं दैनिकमध्यं गत्या गुणितेन अहरगणेन मध्यं ग्रहाः अतः सूर्यसिद्धान्ते अयं श्लोकः तत्र
वर्तते यथा स्वभगणाभ्यस्तो दिनराशि उपवासरैः विभाजितो मध्यगत्या भगणातिर्ब्रहो भवेत्। अर्थात अस्य श्लोकस्य व्याख्या वर्तते दिनराशि अविष्टाहरगणः, दिनराशि नाम अहरगणः अविष्टाहरगणः, यथा यत्कालकैः स्वभगणाभ्यस्तैः गृहस्थ आत्मभगणैः गुणिता तथा उपासरैः तात्कालिकैः तत्जातीये सावन्दिनैः, अर्थात युगीय सावनी सावनैः वा कल्पीय सावनैः वा विभाजितः भक्तः तदा लब्धि प्राप्यते। मध्यम गत्या अर्थात मध्यम गतिमानेन भगणादि भगणराशि अंशकला विकला विवात्मकाः ग्रह यस्य भगणाः गुणकत्वेन गृहीता सा ग्रहा भवेत् स्यात् इत्यर्थः। अस्य श्लोकस्य सरलार्थः वर्तते यत्र अविष्ट अर्हणा यत्कालकैः आत्मभगणैः युगपठितैः कल्पपठितैर्वा स्वभगणैः गुणिता तथा युगसावनैः कल्पसावनैर्वा भक्ता तदा लब्धि मध्यं गतिमानेन भगणराशि कला विकला विकला विभात्मकः ग्रहः स्यात्। अत्र अनुपाता वर्तते यत् कुदिनैः कल्पकुदिनैर्वा यदि गृहस्थ योगभगणाः कल्पभगणाः वा लभ्यन्ते तदा एकेन कुदिनेन किम् इति एकस्मिन् सावन्दने तद्ग्रहस्थ मध्यमा गति सञ्जायते। ततो यदि एकस्मिन् सावन्दने यं ग्रहगति तदा अविष्टसावनाहरगणे किम् इति फलं भगणादि भगणादिको मध्यं ग्रहः भवेत्। अथ सूत्रमाध्यमेन वयं वक्तुं शक्नुमः युगसावन्दिनैः युग ग्रहभगणाः लभ्यन्ते तदा अहरगणेन किं मध्यं ग्रहः। सिद्धान्तश्रोमणोऽपि भास्कराचार्येण उक्तं द्युचरचक्रहतो दिनसञ्चयः क्वह हृतौ भगणादि फलं ग्रह दशशिरः पुरी मध्यं भास्करे चितिसन्निधिः सति मध्यमा। अर्थात् अस्य श्लोकस्य अयम् आशयः वर्तते यत् अहरगणे भगणगुणे कुह हृते मध्यमो ग्रहो भवति। स च लङ्कायां मध्यमेरवौ क्षितियासन्ने कदाचित् ऊर्ध्वस्थिते कदाचित् अधास्थिते भवतीति गेयम्। तदापि पुनः अनुपाता क्रियते कल्पकुदिनैः कल्पग्रहभगणाः लभ्यन्ते तदा अहरगणेन किम् इति भगणादिग्रहः। इष्टकालिक मध्यम ग्रहाणां ज्ञानं त्रैराशिकानुपातेन यदि कल्पदिने कल्पीय ग्रहे भगणाः प्राप्यन्ते तदा इष्टाहरगणे किम् इति भगणादि ग्रह। अहरगणेन आगताः ग्रहाः मध्यमार्बुदे कालिकाः क्षितियासन्नाः भवन्ति। क्षितियासन्नाः लङ्कायां मध्यमार्बुदे कालिकाः सन्ति इमे ग्रहाः इति मन्यन्ते भास्कराचार्यादि ब्राह्मपक्षीयाः। परन्तु सौरपक्षीयास्तु कथ्यन्ते यत् मध्यमार्गजन्य अर्धरात्रिकाः ग्रहाः सन्ति ते तदा चितिजासन्नाः लङ्कायां भवन्ति। अस्य विषयस्य प्रसङ्गे कमलाकरभट्टेन कथितं यथा लङ्का मध्यार्धस्थः यं कोट्युदेप्यं मध्यमार्गोदये सिद्धा प्राहुर्नेत्यबुधा भ्रमात्। सिद्धान्तशेखरेऽपि श्रीपतिनापि कथितम् अहर्गणे सोदय सङ्गुणे हृते क्वहि गता स्युः खचरोदया फलं तदूनितो भभ्रं सम्भवो ग्रह प्रजायते मध्यखेचरोऽथवा अर्थद्यथा। अर्थात् अस्य श्लोकस्य अयम् आशयः आचार्यः प्रतिपादयति यदि कल्पकुदिनैः कल्पसोदयाः लभ्यन्ते तदा इष्ट अहर्गणे कियन्ता इति गतसोदयाप्तिः, ततः द्वितीयम् इति कल्पभूदिनैः कल्पनक्षत्रभगणाः लभ्यन्ते तदा अहर्गणेन कीदृशाः इति यातनक्षत्रवर्तिना भवग्रहाप्ति, ततः तृतीयम् अपि तृतीयः अपि अनुपातः क्रियते यदि कल्पनक्षत्रचक्रभवग्रहे कल्पशोदयशोधनेन कल्पग्रहे भगणाः लभ्यन्ते तदा इष्टनक्षत्रचक्रभवग्रहे इष्टग्रहशोदयशोधनेन क इति इष्टग्रहाप्ति इति प्राप्यते। ब्राह्मस्फुटसिद्धान्तेऽपि ब्रह्मगुप्तेनापि कथितम् इष्टग्रहभगणागुणात् अहर्गणात् कल्पसावं द्युहृतात् भगणादिफलं मध्यो लङ्कायां भास्करौ दैकः।
अर्थात सिद्धांत श्रेय सिद्धांत दर्पणे भी उक्तम अतीतो हरगणा स्वासो मगणे गुणितो हृता कल्प भूत विषय मध्यो मगणा अधिग्रहो भवेत। अर्थात कल्प कल्प साबंधने ही कल्प भगणाः लभ्यन्ते तहदा अहरगणेन किम् इति अहरगण संबंधी ग्रह तत् प्राप्यते। अर्थात कल्प साबंधने ही कल्प ग्रह भगणाः लभ्यन्ते तदा अहरगणेन तत्र मध्यं ग्रह प्राप्यते। सर्वैः आचार्यैः त्रिरासिक अनुपातेन तत्र मध्यं ग्रह साधिता गुणिताः उदिनाप्ताः स्युभासलिप्ता विलिप्तिका ग्रहलागौ करणग्रन्थेऽपि अथ मध्यम सूर्यानयन प्रकारः गणेश देवज्ञः प्रतिपाद्यते। स्वखनक लभहीनो द्विव्रजोर्क ज्ञा शुक्राः कथिति हृत गणोन्नो लिप्तिकांशु लिप्तिकांशु अंशकाद्याः। अर्थात स्वखनक लभहीना निजेन सत्यंशेन रहिता द्विव्रजः देवसाम समूह अहरगणा लिप्तिकासु कलासु खतिति हृत गणोनः सार्ध सत भक्त जिन गणोनः कार्य तदा अंशकाद्याः अंशकला विकलात्मकाः अर्थ ज्ञा शुक्राः अर्थात सूर्य बुध शुक्राः भवेयुः। पुनः गणेश दैवज्ञः मध्यम मध्यम चंद्रानेन प्रकारे कथयति गण मनु हतिरिन्दु स्वात्रि भूभागहीना खमनु हृत गणोनः लिप्तिकांशु अंश पूर्वः। अर्थात मध्यम चंद्र चंद्रशादने विवृणोति तत्र गणेश दैवज्ञः स्वाद्रि भूभागहीना अर्थात स्वकीय सप्तदशांशेन हीना गणमनुहति अर्थात चतुर्दश गुणितात् अहरगणः लिप्तिकासु अंशेषु खमनुहृत गणोनः चत्वारिंशत् अधिक शत भक्तात् अहरगणेन हीना चेद् अंशपूर्वः अंशकलवि अंश कला विकला सहिता इंदु चंद्र भवति इति अनेन प्रकारेण तत्र प्रतिपादितम्। अथ चंद्रोच्च साधन प्रकार नवहृत दिन संगा चंद्र तुंगम लवाद्यम भवति खनक भक्त द्विप्रजोक्त लिप्तम। अर्थात चंद्रोच्च साधन विषय गणेश देव दैवज्ञ कथयति कथयति नवहृत दिन संगा अर्थात नव भक्त अहरगणः ख नग भक्त द्विव्रजा द्विव्रजोक्त द्विव्रजोक्त लिप्तम। अर्थात सप्त सत्या भक्तेन अहरगणेन सहिताः लिप्ताः अंशकाः यस् तत् लवाद्यम् अंशपूर्वं चन्द्रतुङ्गम् अर्थात् चन्द्रोच्चं भवति। अथ मध्यं राहोः आनयनप्रकारः प्रतिपादयति गणेशदैवज्ञः नवकूभि इसु वेदै घस्तसङ्गात् विधाप्तात् फललौकलिकैक्यं स्यात् स्याद् अभु चक्रशुद्धः। अर्थात् नवकूभि एकोनविंशत्य इसुवेदैः पञ्चचत्वारिंशता द्विधा भागद्वये घस्त्रसङ्गात् अहरगणात् आप्तात् भक्तात् फललौकलिकैक्यं फलयोः लौकलिकयोः अंशाधिकलाधिकयोः ऐक्यं चक्रशुद्धि अर्थात् द्वादशराशितो अल्पीकृतः अभु राहु स्यात् अयम् अत्र आशयः। अथ मध्यम मंगल साधने भी तत्र गणेश दैवज्ञा कथयति द्विघ्ना दशवी गुणिता दिन गण अहरगणा द्विधा स्थाप्यः एकत्र अंगभूभि एकोनविंशत्या अपरत्र त्रिशैलैः त्रिशक्त्या भक्ता चेत् फलांशक कला विवरम अंश कला रूपयोः अंतरम कुजः भौमः स्यात्। अथ बुध केन्द्रालयन प्रकार विषये पुनः कथयति आचार्यः गणेश दैवज्ञः त्रिघ्नो गणः स्वसु दीर्घ लव युग ज्ञा शीघ्र केन्द्रम लवाद्य लवाद्धि गुणाप्त गणोनिलिप्तम। अर्थात बुध केन्द्र साधन विषये कथयति त्रिघ्ना त्रिगुणितः अहरगणः स्वसु दीर्घ लव युग अर्थात स्वकीय अष्टाविंशत्यंशादि सहिता लवादि शीघ्र केन्द्रम भवति तत् शीघ्र केन्द्रम अहिगुणाप्त गणोनिलिप्तम अष्टत्रिंशताप्तेन गणेन लिप्तम सत् लवादि अंशादि या शीघ्र केन्द्रम बुध केन्द्रम भवति। अथ मध्यम गुरोः आनयन प्रकारः द्विपिण्डोर्क भक्तो लवाद्यो गुरु स्यात् द्विपिण्डात्क शैलाप्त लिप्ता विहीना अर्थात
अस्त अर्घभक्ताभिपुण्डः द्विपिण्डात् कषैलाप्तलिप्ताभिहीना लवाद्या गुरुः स्यात्। अर्थात् गुरोः साधनम् अर्घभक्ता द्वादश कृतः द्विपिण्डः अहरगणः। द्विपिण्डात् तस्मात् कषैलाप्तलिप्ताभिहीना अर्थात् सप्तति भक्तकलारहितः कर्तव्य सा एव लवाद्या अंसादि प्रमुखा गुरुः स्यात्। अथ केन्द्रशुक्राणेन प्रकारा त्रिगुण द्यूपिंड पिंडा द्विधाक्षैः कुक्कुव भाव्यै आप्तांश योगो भृगोः आशु केन्द्रम्। त्रि निघ्न द्यूपिंडात् त्रिगुणितात् अहरगणात् अक्षैः पञ्चभिः अपरत्र कु इव अवजयी अर्थात् एक अशीत्यधिक शतेन द्विधा स्थान द्वे स्थापित्वा अवाप्तांश योगः लब्धांश योगः भृगोः शुक्रस्य आशुकेन्द्रं शीघ्रकेन्द्रं भवति। अथ मध्यमशनेः आनेन प्रकारः अपि प्रतिपाद्यते गणेश दैवज्ञः। काव्युद्धृतो दिनगणोऽंशुमुखः शनि स्यात् षट् भूहृत गणात् फलयुक्तिकाट्याः। अर्थात् काव्युद्धृतः दिनगणः षट् पञ्च भूहृत गणात् फलयुक्तिकाट्या अनुसमुखः शनि स्यात्। अथ मध्यमशनि साधनम् काग्निधृता त्रिशत वक्ता दिनगणा अहरगणा षट भूहृत गणात् अर्थात् षट पञ्चाधिक शत भक्तात् दिनगणात् फलिप्तिकाट्याः प्राप्तकलादि सहिताः अंशमुखाः अंशाद्याः शनि स्यात्। एवं सर्वेषां ग्रहाणां तत्र आनेन प्रकारः प्रतिपादितः। इदानीम् अयिभो छात्राः भवतां समक्षं चित्रप्रदर्शनं तत्र उपस्थाप्यते। अहरगणे भगणगुणे कुहृते मध्यमो ग्रहो भवति। स च लङ्कायां मध्यमे रवौ क्षितिजासन्ने कदाचित् ऊर्ध्वस्ति कदाचित् अधस्थिते भवति इति गेयम्। कल्पकुदिनैः कल्पत्रयभगणाः लभ्यन्ते तदा अहरगणेन किम् इति भगणादिग्रहः अयम् अनुपातः क्रियते। तदनन्तरं च अहरगणमाध्यमेन तत्र मध्यमसूर्यः पुनः अहरगणः तत्र कल्पद्रयभगणाः कल्पकुदिनैः तत्र भक्ता एवमेव सूर्यस्य तत्र मध्यं मानं प्राप्यते। तदनन्तरं च चन्द्रस्य मध्यं मानं प्राप्यते। एवमेव शुक्रस्य अपि मध्यं मानं प्राप्यते। पुनः मध्यं युगसावन्दिनैः शनिः भगणाः शनेः युगसावन्दिनैः शनेः भगणाः लभ्यन्ते तदा अहरगणेन शनिसम्बन्धि मानं प्राप्यते। सारांशरूपेण वयं वक्तुं शक्नुमः ग्रहाणां गतिवशात् यद् आनयनं तद् मध्यं ग्रहानयनम् इति उच्यते। सिद्धान्तग्रन्थेषु एकस्मिन् कल्पे महायुगे वा ग्रहाणां मन्दोच्चानां चलोच्चानां गृहपातानां च भवनाः पठिताः सन्ति। तत्रैव कल्पकुदिनसङ्ख्या महायुगे कुदिनसङ्ख्या च कथिता। भास्करेण प्राचीन आगम ग्रन्थानुसारेण एव ग्रहाणां मन्दोच्च चलोच्च गृहपातानां च भगणाः पठिताः सन्ति। तेन वास्योत्पत्तौ स्पष्टं कथितं यत् गृहमन्दोच्च शीघ्रोच्च पाताः स्वस्वमार्गेषु गच्छन्ताः एतावता पर्यानकल्पे कुर्वन्ति अत्र आगमः एक प्रमाणं। स च आगमो महतः कालेन लेखक अध्यापक अध्येत्री दोषैः बहुधा जातः। तदा कथमस्य इदं प्रमाणम्? अथ यदि एवम् उच्यते गणित स्कन्द उत्पत्तिमानेन एव आगमः प्रमाणम्। आगम प्रमाणम् एव स्वीकरणीयम्। उत्पत्त्या ये सिद्ध्यन्ति भवनाः ते ग्राह्याः तदपि न यतोति प्राज्ञेन पुरुषेण उत्पत्ति ज्ञातुम् एव शक्यते न तया तेषां भगणानां इयत्ता कर्तुं शक्यते पुरुषायुषः अल्पत्वात्। उत्पत्तौ तु ग्रहा प्रत्यहं यन्त्रेण वेद्य भगणान्तं यावत् एवं शनिश्चरश्च तद् वर्षाणां त्रिशत भगणः पूर्यते। मन्दोच्चानां तु वर्षशतैः अनेकैः अतः नायम् अर्थः पुरुषाध्या इति। तदनन्तरं च पुनः सारांशरूपेण वयं वक्तुं शक्नुमः आचार्यभास्करस्य कथनस्य अभिप्रायोऽयं वर्तते यत् तत्कालगणितपठनपाठनात् अनेकपरम्पराः प्रचलिताः आसन्। अतः केषुचित् परिपाटिषु लेखक अध्यापक
अध्येत्रीणां प्रमादवशात् दोषपदं सम्भावना प्रकटिता यथा च तेन पूर्वं स्पष्टीकृतं यत् ग्रहाणां मन्दोच्च चलोच्च पातादीनां गतेः अल्पत्वात् पुरुषायुषः अल्पत्वाच्च न तेषां यत्ता कर्तुं शक्यते। अतः तस्मिन् काले ब्रह्मगुप्तगणितस्य स्पष्टत्वात् भास्करेण ब्रह्मगुप्तस्वीकृत आगमोऽङ्गीकृतः। अनेन प्रकारेण कल्पीयानां महायुगानां युगीनां वा कुदिनानां ग्रहगणाः ज्ञानात् अविष्टहरगणवशात् अनुपातेन मध्यं ग्रहानयनं विधीयते। तत्र अनुपातः कल्पकुदिनैः कल्पग्रहवगणाः अहरगणेन किमिति भगणादि मध्यं ग्रहः साध्यते। अनेन प्रकारेण तु आनीता ग्रहाः दशसरपुरिमध्यं भास्करे चितिस्सन्निधिके सति मध्यमा इति भास्करोक्तलक्षणात् लङ्कायां चितिस्सन्निधौ मध्यमार्कोदयकालिका सिद्ध्यन्ति। उदयान्तरेण संस्कारेण च ते क्रान्तिवृत्तिये मध्यमार्कोदयकालिका भवन्ति। अनेन एव अनुपातेन अन्यग्रन्थेषु मध्यङ्ग्रहणेन विधीयते। किन्तु सूर्यसिद्धान्तग्रन्थेषु मध्यङ्ग्रहाः एते लङ्कायां निशीतकालिकाः सिद्ध्यन्ति। ते तु तत्तद्ग्रन्थोक्त अर्हणवशात् विज्ञेयः। भवद्भि अयि भो छात्राः, भवद्भि अयं पाठः तत् समीचीनतया तत्र अयं पाठः भवद्भिः समीचीनतया पठिता ज्ञातः सारांशरूपेण वयं सर्वं ज्ञातवन्तः इत्युक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।